मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तत्कुणलब्धये। बोली पंच परमेष्ठी भगवान की जय। आचार्य उमा स्वामी जी महाराज की जय। प्रथम अध्याय सम्यक दर्शन ज्ञान चारित्राणि मोक्ष मार्गः। तत्वार्थ श्रद्धानं सम्यक दर्शनं तन्निसर्गादधिगमाद्वा जीवा जीवाश्रव बंध संबर निर्जरा मोक्षास्तत्वं नामस्थापना द्रव्य भावतस्तन्यासः प्रमाण नयैरधिगमः निर्देश स्वामित्व साधनाधिकरण स्थिति विधानतः सत्संख्या क्षेत्र स्पर्शन कालांतर भावाल्प बहुत्वैश्च मति श्रुतावधि मनः परयय केवलानि ज्ञानम् तत्प्रमाणे आद्य परोक्षम प्रत्यक्ष मन्यत मति स्मृति संज्ञा चिंता विनिबोध इत्यनर्थांतरम तदिंद्रियानिंद्रिय निमित्तम अवग्रहे हावाय धारणाः बहुविध क्षिप्राणि श्रुतानुक्त ध्रुवाणां क्षेत्राणाम् अर्थस्य व्यञ्जनस्यावग्रहः न चक्षुरनिन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वयनेक द्वादश भेदं भव प्रत्ययोवधिर्देवनारकाणां क्षयोप्सम निमित्तः षट् विकल्पः शेषाणां ऋजु विपुलमति मनः परययः विशुद्ध प्रतिपाताभ्यां तद्विशेषः विशुद्धि क्षेत्र स्वामी विषयेभ्यो वधि मनः परययोः मति श्रुतयोरनिबन्धो द्रव्येषु सर्वपर्यायेषु रूपेष्ववधिः तदनन्तभागे मनः परययस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदेकस्मिन्ना चतुरभ्यः मतिश्रुतावधयो विपर्ययश्च सदसतोरविशेषाद् यत्रक्षोपलब्धे रुन्मत्तवत् नैगम संग्रह व्यवहार ऋजुसूत्र शब्द समविरूढैवं भूता नयाः इति तत्त्वार्थसूत्रे प्रथमो अध्यायः। द्वितीय अध्याय औपशमिक छायिकौ भावौ मिश्रश्च जीवस्य स्वतत्वमौदैकपारिणामिकौ च द्विनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं सम्यक्तचारित्रे ज्ञान दर्शन दान लाभ भोगोपभोग वीर्याणि च ज्ञानाज्ञान दर्शन लब्ध्य चतुस्त्रि पंचभेदाः सम्यक्त चारित्र संयमा संयमाश्च कति कसाय लिंग मिथ्या दर्शनाज्ञान संयता सिद्धलेस्याश्चतुश्चतुस्त्रैकैकैक षट् भेदाः जीव भव्या भव्यत्वानि च उपयोगो लक्षणम् स द्विविधोष्ट चतुर्भेदः संसारिणो मुक्ताश्च समनस्काः संसारिणस्त्रस्थावराः पृथिव्यप्तेजो वायु वनस्पतयः स्थावराः द्विन्द्रियादयस्त्रशाः पंचेन्द्रियाणि द्विविधानि निर्वृत्त्युपकरणे द्रव्येन्द्रियम् लब्ध्युपयोगौ भावेन्द्रियं स्पर्शन रसन घ्राण चक्षुः श्रोत्राणि स्पर्श रस गंध वर्ण शब्दास्तदर्थाः श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं क्रमी पिपीलिका भ्रमर मनुष्यादीनामेकैकवृद्धानि संगिनः समनस्काः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक् चतुरभ्यः एकसमयाविग्रह एकं द्वौ त्रीन् वानाहारकः सम्मूर्छन गर्भोपपादा जन्म सचित्तशीतसंवृताः शीतरा मिश्राश्चैकसस्तत्योनयः जरायुजाण्डजपूतानां गर्भः देवनारकाणामुपपादः शेषाणां सम्मूर्छनम् औदारिक वैक्रियकाहारक तैजस कर्मणानि शरीराणि परं सूक्ष्मं प्रदेशतो संख्येयगुणं प्राग तैजसात् अनन्तगुणे परे अप्रतिघाते अनादिसम्बन्धे च
सर्वस्य तदादीनि भाज्यानि युगपदेकस्या चतुरभ्यः निरुपभोगमन्त्यं गर्भसम्मूर्छनच्माद्यम् औपपादिकं वैक्रियकं लब्धिप्रत्ययं च तैजसमपि शुभं विशुद्धमभ्यागाति चाहारकं प्रमत्तसंयतस्यैव नारकसम्मूर्छिनो नपुंसकानि न देवाः शेषास्त्रिवेदाः औपपादिकचरमोत्तमदेहासङ्ख्येयवर्षायुषो नपवर्त्यायुषः इति तत्त्वार्थसूत्रे द्वितीयोऽध्यायः। तृतीयोऽध्याय रत्नशर्करा बालुका पङ्कधूम तमो महातमः प्रभाभूमयो घनाम्बुवाताकाशप्रतिष्ठाः सप्ताधोदाः तासु 30 पंचविंशति पंचदश दश त्रिपञ्चोनैकनरकशतसहस्राणि पञ्च चैव यथाक्रमं नारका नित्या शुभतरलेश्या परिणामदेहवेदनाविक्रियाः परस्परोदीरितदुःखाः संक्लिष्टासुरोदीरितदुःखाश्च प्राक् चतुर्थयाः तेष्वेक्त्रिसप्तदश त्रयस्त्रिंशत्सागरोपमा सत्त्वानां परा स्थितिः जम्बूद्वीपलवणोदादयः शुभनामानो द्वीपसमुद्राः द्विर्विष्कम्भाः पूर्वपरिक्षेपिणो वलयाकृतयः तन्मध्ये मेरुनाभिर्वृत्तो योजनशतसहस्रविष्कम्भो जम्बूद्वीपः भरतहैमवत हरिविदेहरम्यक हैरण्यवतैरावतवर्षाः क्षेत्राणि तद्विभाजिनः पूर्वापरायता हिम्बन्महाहिम्बन्निषद्नीलरुक्मिशिखरिणो वर्षधरपर्वताः हेमार्जुनतपनीयवैडूर्यरजतहिममयाः मणिविचित्रपार्श्वा उपरिमूले च तुल्यविस्ताराः पद्ममहापद्मतिगिञ्छकेसरी महापुण्ड्रीकपुण्ड्रीका हृदास्तेषामुपरि प्रथमो योजनसहस्रामस्तदर्धविष्कम्भो हृदः 10 योजनावगाः तन्मध्ये योजनं पुष्करं तद्द्विगुणा हृदाः पुष्कराणि च तन्निवासिन्यो देव्यः श्रीहरिधृतिकीर्तिबुद्धिलक्ष्म्यः पल्योपमस्थितयः ससामानिकपरिषत्काः गङ्गासिन्धुरोहित्रोहिताश्यां हरितहरिकान्ता सीता सीतोदा नारीनरकान्ता सुवर्णरूप्यकूला रक्ता रक्तोदाः सरितस्तन्मध्यगाः द्वयोर्द्वयोः पूर्वः पूर्वगाः शेषास्त्वपरगाः 14 नदीसहस्रपरिवृता गङ्गासिन्ध्वादयो नद्यः भरतः 26 पञ्चयोजनशतविस्तारः 6 चैकोनविंशतिभागा योजनस्य तद्द्विगुणविस्तारा वर्षधरवर्षा विदेहान्तः उत्तरदक्षिणतुल्याः भरतैरावतयोर्वृद्धिह्रासौ 6 समयाभ्यामुत्सर्पिण्यवसर्पणीभ्यां ताभ्यामपरा भूमयोऽवस्थिताः 1 2 3पल्योपमस्थितयो हैमवतकहारीवर्षकदैवकुर्वकाः तथोत्तराः विदेहेषु संख्येयकालाः भरतस्य विषकम्भो जम्बूद्वीपस्य 90% द्विर्धातकी खण्डे पुष्करार्धे च प्राग्मानुषोत्तरान् मनुष्याः आर्यामलिच्छाश्च भरतैरावतविदेहा गर्भभूमयोऽन्यत्र देवकुरुत्तरकुरुभ्यः निरीस्थितिपरावरे त्रिपल्योपमान्तरमुहूर्ते तिर्यग्योनिजानां च इति तत्त्वार्थसूत्रे तृतीयोऽध्यायः। चतुर्थोऽध्यायः देवाश्चतुर्निकायाः आदितस्त्रिषु पीतान्तलेश्याः तसाष्टपञ्चद्वादशविकल्पाः कल्पोपपन्नपर्यन्ताः इन्द्रसामानिकत्रायस्त्रिंशपारिषदात्मरक्षलोकपालानीकप्रकीर्णकाभियोग्य किल विशिकाश्चैकशः त्रयस्त्रिंशलोकपालवर्जयाभ्यन्तरज्योतिष्काः पूर्वयोर्द्वीन्द्राः कायप्रविचारा ईशानात् शेषा स्पर्शरूपशब्दमनःप्रविचाराः परिप्रविचाराः
भवनवासिनो शुरनाग विद्युत सुपर्णाग्निवातस्तनितोदधि द्वीपदिक्कुमाराः व्यन्तराः किन्नर किंपुरुषमहूरगन्धर्वयक्षराक्षसभूतपिशाचाः ज्योतिष्काः सूर्याचन्द्रमसौ ग्रहनक्षत्रप्रकीर्णकतारकाश्च मेरुप्रदक्षिणा नित्यगतयो नृलोके तत्कृतः कालविभागः बहिरवस्थिताः वैमानिकाः कल्पोपपन्नाः कल्पातीताश्च उपरि सौधर्मैशान सानत कुमार माहेन्द्र ब्रह्म ब्रह्मोत्तरलान्तौकापिष्ट शुक्र महाशुक्र सतार सहस्रारीश्वानद प्राणतयोरारणाच्युतयोर्नवसु ग्रैव्यकेषु विजय वैजयन्त जयन्ता पराजितेषु सर्वार्थसिद्धौ च स्थिति प्रभाव सुखद्युतिलेश्या विशुद्धीन्द्रियावधि विषयतोऽधिकाः गति शरीर परिग्रहाभिमानतो हीनाः पीतपद्मशुक्ललेश्याद्वित्रिशेषेषु प्राग्रैव्यकेभ्यः कल्पाः ब्रह्मलोकालय लौकान्तिकाः सारस्वतादित्यवह्निरुणगर्दतोयतुषिताव्याबाधारिष्टाश्च विजयादिषु द्विचर्माः औपपादिकमनुष्येभ्यः शेषास्तिर्ययोनयः स्थितिर्सुरनागसुपर्णद्वीपशेषाणां सागरोपमाणि पल्योपमार्दहीनमिताः सौधर्मैशानयोः सागरोपमेऽधिके सानत्कुमारमाहेन्द्रयोः त्रिसप्तनवैकादश त्रयोदश पञ्चदश विरधिकानि तु आरणाच्युतादूर्ध्वमेकैकेन नवसु ग्रैव्यकेषु विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपमधिकं परतः परतः पूर्वापूर्वान्तरा नारकाणां च द्वितीयादिषु 10 वर्षसहस्राणि प्रथमायां भवनेषु च व्यन्तराणां च परापल्योपमधिकं ज्योतिष्काणां च तदष्टभागोपरा लौकान्तिकानामष्टौ सागरोपमाणि सर्वेषाम् इति तत्त्वार्थसूत्रे चतुर्थ अध्यायः। पंचमध्याय अजीवकाया धर्माधर्माकाशपुद्गलाः द्रव्याणि जीवाश्च नित्यावर्तितानि रूपिणः पुद्गलाः आकाशादेकद्रव्याणि निष्क्रियाणि च असंख्येया प्रदेशा धर्माधर्मैकजीवानाम् आकाशस्यानन्ताः संख्येयाश्च पुद्गलानां नाडुः लोकाकाशेवगाः धर्माधर्मयोः कृत्स्ने एकप्रदेशादिषु भाज्यः पुद्गलानाम् असंख्येयभागादिषु जीवानां प्रदेशसंहारविषत्पाभ्यां प्रदीपवत् गतिस्थित्युपग्रहौ धर्माधर्मयोरुपकारः आकाशस्यावगाः शरीरवाङ्मनः प्राणापानाः पुद्गलानां सुखदुःखजीवितमरणोपग्रहाश्च परस्परोपग्रहो जीवानां वर्तनापरिणामक्रियापरत्वापरत्वे च कालस्य स्पर्शरसगन्धवर्णवन्तः पुद्गलाः शब्दबन्धसौक्ष्मस्थौल्यसंस्थानभेदतमश्छायातपोद्योतवन्तश्च अणवः स्कन्धाश्च भेदसंघातेभ्य उत्पद्यन्ते भेदादणुः भेदसंघाताभ्यां चाक्षुषः सद्द्रव्यलक्षणम् उत्पादव्ययद्रव्ययुक्तं सत् तद्भावाव्ययं नित्यम् अर्पितानर्पितसिद्धेः स्निग्धरूक्षत्वाद्बन्धः न जघन्यगुणानां गुणसाम्ये सदृशानां द्वैधिकादिगुणानां तु बन्धेधिकौ पारिणामिकौ च गुणपर्ययवद्द्रव्यं कालश्च सोऽनन्तसमयः द्रव्याश्रया निर्गुणा गुणाः तद्भावः परिणामः इति तत्त्वार्थसूत्रे पंचमध्यायः। षष्ठमध्याय कायवाङ्मनः कर्मयोगः स आश्रवः शुभापुण्यस्याशुभापापस्य स कषायाकषाययोः साम्प्रायिकेर्यापथयोः इन्द्रियकषायावृत्क्रियाः पञ्चविंशतिसङ्ख्याः पूर्वस्य भेदाः तीव्रमन्दज्ञाताज्ञातभावादिकरणवीर्यविशेषेभ्यस्तद्विशेषः अधिकरणं जीवाः
आद्यं संरम्भ समारम्भारम्भ योगकृतकारितानुमत्कषायविशेषैस्त्रिस्त्रिस्त्रिश्चतुश्चैकशः निर्वर्तना निक्षेप संयोग निसर्गा द्वित्रिभेदाः परं तत्प्रदोषनिर्नवमात्सर्यान्तराया साधनोपघाता ज्ञानदर्शनावरणयोः दुःखशोकतापाक्रन्दनवद् परिदेवनान्यात्मपरोभयस्थानान्यषद्वेद्यस्य भूतवृत्त्यनुकम्पादानशरागसंयमादियोगः क्षान्तिः शौचमिति सद्वेद्यस्य केवलीश्रुतसङ्गधर्मदेवावरणवादो दर्शनमोहस्य कषायोदयात् तीव्रपरिणामाश्चारित्रमोहस्य बह्वारम्भपरिग्रहत्वं नारकस्यायुषः मायातैर्यग्योनस्य अल्पारम्भपरिग्रहत्वं मानुषस्य स्वभावमार्दवं च निःशीलवृत्तित्वं च सर्वेषां सरागसंयम संयमाकाम निर्जराबालतपांसि दैवस्य सम्यक्त्वं च योगवक्रता विषमवादनं चाशुभस्य नाम्नः तद्विपरीतं शुभस्य दर्शनविशुद्धिर्विनयसम्पन्नता शीलवृत्तिस्वनतिचारो भीक्षणज्ञानोपयोग संवेगौ शक्तितस्त्याग तपसि साधुसमाधिर्वैयावृत्त्यकरणमर्हदाचार्य बहुश्रुतप्रवचनभक्तिरावश्यका परिहाणि मार्गप्रभावना प्रवचनवत्सलत्वमिति तीर्थकरत्वस्य परात्मनिन्दा प्रशंसे सतसद्गुणोच्छादरोद्भावेन च नीचैर्गोत्रस्य तद्विपर्ययो नीचैर्वृत्त्यनुतसेकौ चोत्तरस्य विघ्नकरणमन्तरायस्य इति तत्त्वार्थसूत्रे षष्ठमध्यायः। सप्तमध्याय हिंसानिरतस्तेया ब्रह्मपरिग्रहेभ्यो विरतिर्वृतं देशसर्वतोऽनुमहति तत्स्थैर्यार्थं भावनाः पञ्च वाङ्मनोगुप्तिर्यादान्यक्षेपणसमित्यालोकितपानभोजनानि पञ्च क्रोधलोभभीरुत्वहासप्रत्याख्यानान्यनुवीचि भाषणं च पञ्च शून्यागारविमोचितावासपरोपरोधाकरणभैक्षशुद्धिशधर्मा विषमवादाः पञ्च स्त्रीरागकथाश्रवणतन्मनोहराङ्गनिरीक्षण पूर्वरतानुस्मरण विरश्रेष्ठरस्वशरीरसंस्कारत्यागाः पञ्च मनोज्ञामनोज्ञेन्द्रियविषयरागद्वेषवर्जनानि पञ्च हिंसादिस्विहामुत्रापायावद्यदर्शनं दुःखमेव वा मैत्रीप्रमोदकारुण्यमाध्यस्त्यानि च सत्त्वगुणादिक्लिश्यमाना विनयेषु जगत्कायस्वभावो वा संवेगवैराग्यार्थं प्रमत्तयोगात् प्राणव्यप्रोपणं हिंसा असदभिधानं नृतम् अदत्तादानं स्तेयं मैथुनमब्रह्म मूर्छापरिग्रहः निःशल्यो व्रति अगारिनगारश्च अणुव्रतोगारि दिग्देशानर्थदण्डविरतिशामायिकप्रोषधोपवासोपभोगपरिभोगपरिमाणातिथि संविभागवृत्सम्पन्नश्च मारणान्तिकीं शल्लेखनां जोषिता शङ्काकाङ्क्षा विचिकित्सान्यदृष्टिप्रशंसा संस्तवाः सम्यग्दृष्टेरतिचाराः व्रतशीलेषु पञ्च यथाक्रमं बन्धवदच्छेदातिभारारोपणान्नपान्निरोधाः मिथ्योपदेशरघुव्याख्यानकूटलेखक्रियान्याशापहार शाकारमन्त्रभेदाः स्तेन प्रयोगतदाहतादानविरुद्धराज्यातिक्रमहीनातिक्रमानोन्मानप्रतिरूपकव्यवहाराः परविवाहकरणे त्वरिका परिग्रहीता गमनानङ्गक्रीडाकाम तीव्राभिनिवेशाः क्षेत्रवास्तु हिरण्यसुवर्णधनधान्यदासीदासकुप्यप्रमाणातिक्रमाः ऊर्ध्वाधस्त्रियग्व्यतिक्रमक्षेत्रवृत्तिस्मृत्यन्तराधानानि आनयन प्रेषप्रयोगशब्दरूपानुपातपुद्गलक्षेपाः कन्दर्पकौतकुच्यमौखर्याशमिच्छादिकरणोपभोगपरिभोगानर्थक्यानि योगदुष्प्रणिधानानादर अप्रत्यवेक्षिताप्रमार्जितोत्सर्गादान संसारोपक्रमणानादर स्मृत्यनुपस्थानानि सचित्तसम्बन्धसम्मिश्राभिषुद्धपक्वाहाराः सचित्तनिक्षेपापिधानपव्यपदेशमात्सर्ययकालातिक्रमाः जीवितमरणासंसामित्रानुरागसुखानुबन्धनिदानानि अनुग्रहार्थं स्वस्यातिसर्गोदानं विधिद्रव्यदातृपात्रविशेषात् तद्विशेषः
इति तत्त्वार्थसूत्रे सप्तमो अध्यायः। अष्टमोऽध्याय मिथ्यादर्शनाविरतिप्रमादकषाययोगाबन्धहेतवः सकषायत्वाजीवः कर्मणो योग्यान् पुद्गलानादत्ते शबन्धः प्रकृतिस्थित्यनुभवप्रदेशास्तद्विधयः आद्यो ज्ञानदर्शनावरणवेदनीयमोहनीयायुर्नामगोत्रान्तरायाः पञ्चनवद्वयष्टाविंशति चतुर्द्विचत्वारिंशद् द्विपञ्चभेदा यथाक्रमम् मतिश्रुतावधि मनः परययकेवलानां चक्षुरचक्षुरवधि केवलानां निद्रा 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 प्रचला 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 स्त्यानगृत्यश्च सदसद्वेद्ये दर्शनचारित्रमोहनीया कषाय कषाय वेदनीयाख्यास् त्रिद्विनवषोडशभेदाः सम्यक्त्वमिथ्यात्व तदुभयान्यकषाय कषायौ हास्यरत्यरति शोकभयजुगुप्सा स्त्रीपुन्नपुंसकभेदा अनन्तानुबन्धप्रत्याख्यान सञ्जलन विकल्पाश्चैकशः क्रोधमान माया लोभाः नारकतैर्ययोन मानुषदैवानि गति जाति शरीरांगोपांग निर्माण बंधन संघात संस्थान शहनन स्पर्श रसगंध वर्णानुपूर्व गुरु लघुपघात परघाता तपोद्योतोक्षवास विहायोगतयः प्रत्येक शरीर त्रस्सुभग सुस्वर शुभ सूक्ष्म पर्याप्ति स्थिरादेय यशः कीर्ति सेतराणि तीर्थकरत्वं च उच्चैर्नीचैश्च दानलाभ भोगोपभोग वीर्याणाम् आदितस्तृष्णा मंत्रायश्च त्रिंशत्सागरूपं कोटिकोट्यः परा स्थितिः सप्ततिर्मोहनीयस्य विंशतिर्नामगोत्रयोः त्रयस्त्रिंशत्सागरूपमान्यायुषः अपरा द्वादशमुहूर्ता वेदनीयस्य नामगोत्रयोरष्टौ शेषाणामन्तर्मुहूर्ता विपाकोऽनुभवः स यथानां ततश्च निर्जरा नाम प्रत्ययाः सर्वतो योगविशेषात् सूक्ष्मैकक्षेत्रावगाः स्थिताः सर्वात्मप्रदेशेष्वनन्तानन्तप्रदेशाः सदवेद्यस्वभायुर्नामगोत्राणि पुण्यम् अतोऽन्यत् पापम् इति तत्त्वार्थसूत्रे अष्टमोऽध्यायः। नवमोऽध्याय आश्रवनिरोधः संवरः सगुप्ति समिति धर्मानुप्रेक्षा परिचय जय चारित्रैः तपसा निर्जरा च सम्यग् योग निग्रहो गुप्तिः ईर्याभासैषणादान् निक्षेपोत्सर्गाः समितयः उत्तम क्षमा मार्दवार्जव शौच सत्यसंयम तपस्त्यागा किंचन्य ब्रह्मचर्याणि धर्मः अनित्या शरण संसारैकत्वान्यत्वा शुच्याश्रव संवर निर्जरा लोकबोधि दुर्लभ धर्मस्वाख्या तत्त्वानुचिन्तन मनुप्रेक्षाः मार्गच्यवन्निर्जरार्थं परिशोढव्याः परिशः च्युत्पिपासा शीतोष्णदंशमशकनागन्यारति स्त्रीचर्या निषद्या शय्या क्रोशवद याचना लाभ रोग तृणस्पर्श मलसत्कार पुरस्कार प्रज्ञा ज्ञानादर्शनानि सूक्ष्म सांप्राय छदमस्तवीतरागयुश्चतुर्दश एकादशजने बादर्शाम्पराय सर्वे ज्ञानावरणे प्रज्ञाज्ञाने दर्शनमोहान्तराययोर्दर्शनालाभौ चारित्रमोहेनागन्यारति स्त्रीनिषद्याक्रोश याचना शतकार पुरस्काराः वेदनीयशेषाः एकादयो भाज्या युगपद एकस्मिन्नैकोनविंशतिः सामायिकछेदोपस्थापना परिहार विशुद्धि सूक्ष्म सांप्राय यथाख्यातमिति चारित्रम् अनशनवमोदर्यवृत्ति परिसंख्यान रसपरित्याग विविक्त सय्यासन कायक्लेशाबाह्यं तपः प्रायश्चित विनय वैयावृत्य स्वाध्याय वित्तसर्ग ध्यानान्यतरं नवचतुर्दश पंचद्विभेदा यथाक्रमं प्राग्ध्यानात् आलोचना प्रतिक्रमण तदुभय विवेक वित्तसर्ग तपश्चेद परिहारोपस्थापनाः ज्ञान दर्शन चारित्रोपचाराः आचार्योपाध्याय तपस्वी शैक्षग्लान गणकुल संघ साधु मनोज्ञानाम वाचना प्रक्षणानुप्रेक्षाम्नाय धर्मोपदेशाः बाह्याभ्यन्तरोपत्युः उत्तम सहननस्यैकाग्रचिन्ता निरोधो ध्यानमान्तरमुहूर्तात् आर्तरौद्रधर्म शुक्लानि परिमोक्षहेतु आर्तमनुज्ञस्य संप्रयोगे तद्विप्रयोगाय स्मृतिशमनवहारः विपरीतं मनुज्ञस्य वेदनायाश्च
निदानं च तद्विरतदेशविरतप्रमत्तसंयतानां हिंसनतस्ते विषयसंरक्षणेभ्यो रौद्रमविरतदेशविरतयोः आज्ञापाय विपाकसंस्थानविचयाय धर्म्यं शुक्ले चाद्ये पूर्वविदः परे केवलिनः पृथक्त्वैकत्ववितर्कसूक्ष्मक्रिया प्रतिपाति विपरीतक्रिया निवर्तिनी त्रैकयोगकाययोगायोगानाम् एकाश्रये सवितर्कविचारे पूर्वे अविचारं द्वितीयं वितर्कः श्रुतं विचारोऽर्थव्यञ्जनयोगसंक्रान्तिः सम्यग्दृष्टिश्रावकविरतानन्तवियोजकदर्शनमोहछपकोपशमकोपशान्तमोहछपक क्षीणमोहजिनाः क्रमशोषङ्खेयगुणनिर्जराः पुलाकवकुशकुशीलनिरग्रन्थस्नातका निरग्रन्थाः संयमसुतप्रतिसेवनातीर्थलिङ्गलेश्योपपादास्थानविकल्पतः साध्याः इति तत्त्वार्थसूत्रे नवमोऽध्यायः। दशमोऽध्याय मोहक्षयाज्ञानदर्शनावरणान्तरायक्षयाच्च केवलं बन्धहेत्वाभावनिर्जराभ्यां कृत्स्नकर्मविप्रमोक्षो मोक्षः औपशमिकादिभव्यत्वानां च अन्यत्र केवलसम्यक्तज्ञानदर्शनसिद्धत्वेभ्यः तदनन्तरमूर्ध्वं गच्छत्यलोकान्तात् पूर्वप्रयोगाद् असङ्गत्वाद् बन्धच्छेदात् तथागतिपरिणामाच्च आवित्तकुलालचक्रवत् व्यपगतलेपालाम्बुवदेरण्डबीजवदग्निशिखावच्च धर्मास्तिकायाभावात् क्षेत्रकालगतिलिङ्गतीर्थचारित्रप्रत्येकबुद्धबोधितज्ञानावगाहानन्तर संख्याल्प बहुततः साध्यः इति तत्त्वार्थसूत्रे दशमाध्यायः। इस प्रकार से आपके 10 अध्यायों का उच्चारण आपने देखा। इस PDF में कुछ शब्दों में थोड़ी बहुत गलती भी है, कुछ ही शब्दों में, तो उसे भी आप अपनी पुस्तक में से जांच सकते हैं। सभी को